व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फुटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतवृषदैरंशुघः आविर्भूयाद्दनगमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। संस्कृत शौर्यम् इति पटले संबद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते। एतस्मिन् महाभाष्य व्याख्याने विचारः साम्प्रतं न बहुव्रीहौ इति सूत्रविषये प्रचलति। यद्यपि पूर्वदिने तत्र यन्त्रस्य बाधात् समयात् पूर्वमेव व्याख्यानं स्थगितमासीत्, तस्मादेव स्थानात् पुनः अत्र आरभ्यते। तत्र विचारः अभवत् पूर्वदिने यत् विश्वप्रियाय इत्यादिषु स्थलेषु उपसर्जनादेव संज्ञोपसर्जनी भूतास्तु न सर्वादयः इति नियमादेव अत्र सर्वनाम्न संज्ञा न स्यात्, न बहुव्रीहो इति सूत्रम् आवश्यकं नास्ति इति प्रतिपादितम् आसीत्। तदेव स्मारयन् महाभाष्यं वदति भाष्यकारः वदति उपसर्जन प्रतिषेधेनापि एतत् सिद्धमिति। अत्र विचारः पुनः भवति, अयं खल्वपि बहुव्रीहिः अस्त्येव प्राथमकल्पिकः। अत्र प्राथमकल्पिकः बहुव्रीहिः भवति। प्राथमकल्पिकः इत्यस्य किं तात्पर्यम्? एतस्य तात्पर्यं वर्तते यत् प्राथमिकः यः प्रयोगः प्राथमिकल्पिकः बहुव्रीहिः अस्ति, यस्मिन् ऐकपद्यम् अर्थात् एक पदत्वं तत्र भवति। एक पदत्वं नाम एक पद्य, ऐकपद्यं नाम एकार्थी भावः, एक विभक्तिकत्वम्, ऐक विभक्तित्वम् ऐकश्वरीम् इत्युक्तं वर्तते। अर्थात् यदा बहुव्रीहि समासः भवति तदा ऐकश्वर्यमपि भवति। तत्र बहुव्रीहो प्रकृत्या पूर्वपदम् इस सूत्रेण पूर्वपद प्रकृतिस्वरः तस्य भवति। एक विभक्तिकत्वञ्च, एक विभक्तिकत्व नाम एक कारक शक्ति योगत्वम्। एवं स्थितिः भवति। अत्र वस्तुतः तादर्थात् ताच्छाप्त्यम्। एतस्य किं तात्पर्यं वर्तते? यः संज्ञां लभते कार्यं लभते तस्य ग्रहणं भवति इति नियमः। किन्तु अत्र तादृशं नास्ति। अस्य बहुव्रीहि संज्ञा या भवति सापि अलौकिक विग्रहवाक्ये एव भवति। तत्रैव सर्वनाम संज्ञापि प्राप्नोति। तस्मिन्नेव समये अनेन सूत्रेण सर्वनाम संज्ञाः निषेधः भवति इति नियमः। तेन अकस् प्रत्ययः न भवति। तेन तत्कपितृकः मत्कपितृकः इति रूपं जायते। तो अत्र यद्यपि अनेन विवेचनेन ज्ञायते यतोहि तत्र ऐकपद्यम् ऐकश्वर्यम् एक विभक्तित्वं यत् अत्र प्रकल्पितं तत्र लौकिक विग्रहे वाक्ये तथा भवितुमर्हति। किन्तु अनेन तादर्थाच्छाप्त्यम् इत्यनेन यतोहि तत्र समास विचाराय
तत्र अलौकिकप्रक्रियावाक्यमेव आवश्यकं भवति। अत्र लौकिकप्रियवाक्यस्य यत् कथनं वर्तते तदपि तत्र अलौकिकप्रक्रियावाक्यस्यैव तेन ग्रहणं भवति। अत्र अलौकिकप्रियवाक्यम् अलौकिकप्रक्रियायाः विषये बोधकं वर्तते। कथं तत्र लौकिकप्रक्रियावाक्ये बहुव्रीहिसंज्ञा न भवति, बहुव्रीहिसमासकार्यं न भवति। अलौकिकप्रक्रियावाक्ये एव सर्वं प्रवर्तते इति कृत्वा तादर्थाच्छाब्दम् इति उक्तम्। अतः बहुव्रीह्यार्थानि पदानि बहुव्रीहि, तो बहुव्रीहि समास संज्ञार्थानि पदानि कानि सन्ति? अलौकिक प्रक्रिया वाक्ये कथितानि पदानि, तेषाम् अत्र ग्रहणं भवति। तो तद् यत् तादर्थात् ताच्छाब्दं तस्येदं ग्रहणं भवति। एवं रीत्या अत्र वस्तुतः न बहुव्रीहि इति सूत्रस्य आवश्यकता भवति न वा एतद् विषयेपि विचारणीयमस्ति। तत्र भाष्यकारः एतस्य प्रत्याख्यानं तत्र गो नर्दीयस्त्वाः अकस्वरौ तु कर्तव्यो प्रत्यङ्गं मुक्तसंशयं तत्क पितृको मत्क पितृक इत्येव भवितव्यमिति। अर्थात अकच स्वरौ तु कर्तव्यो प्रत्यङ्गं मुक्ति संशयम्। तो अकच प्रत्ययः अथ च स्वर विधानम्। स्वर विधानम् अर्थात सर्वनाम संज्ञकस्य स्वर विधानम्। सर्वनाम संज्ञकस्य स्वर विधानं भवति स्वांग सिटा मदन्तानाम् इति सूत्रेण। अनेन आद्युदात्तता भवति सर्वनाम संज्ञकस्य। प्रत्यङ्गं मुक्त संशयम् अर्थात एतत् कर्तव्यं वर्तते। अर्थात न बहुव्रीहौ इत्यत्र बहुव्रीहि अलौकिक विग्रहवाक्ये बहुव्रीहि घटक यानि पदानि सन्ति अथवा ये शब्दाः सन्ति तेषु तत्र अकच प्रत्ययोऽपि भवति। स्वांग सिटा मदन्तानाम् इति सूत्रेण तत्र आद्युदात्तता भवति। तेन त्वकत् पितृकः मकत् पितृकः इत्येव साधु भवति। किन्तु न बहुव्रीहौ इति सूत्रे विद्यमाने तथा न भवितुमर्हति बहुव्रीहि विषये अलौकिक प्रक्रियावाक्ये बहुव्रीहि संज्ञायाः निषेधात् सर्वनाम संज्ञायाः निषेधात्। तो अनया रीत्या न बहुव्रीहौ इति सूत्रं प्रत्याख्यातं भवति। किन्तु तत्र किञ्चित् विचारणीयं वर्तते। यद्यपि सामान्येन सर्वेपि टीकाकाराः विचारकाः एतद्विषये इत्थमेव स्वीकृतवन्तः यत् न बहुव्रीहि इति सूत्रं प्रत्याख्यातं भवति। किन्तु एकः विचारकः यः स्वसमये अतीव वैदुष्येन प्रसिद्धः आसीत्, सर्वापति सर्वोपाध्यायः, सः लक्ष्मी टीकायाम् एतस्मिन् सूत्रे किञ्चित् भिन्नं विचारयति। सः कथयति यत् भाष्यकारः यत् अकस्वरौ तु कर्तव्यो प्रत्यङ्गं मुक्त संशयं त्वकत् पितृक मकत् पितृक इत्येव भवितव्यमिति यत् उक्तवान्। किन्तु एतद्विषये किमपि कमपि विचारं न प्रस्तुतवान्। अन्यथा भाष्यकारस्य या शैली वर्तते तद्रीत्या प्रत्याख्यान समये तस्य विषये सम्यक् विचारं ददाति। अत्र खण्डन विषये कश्चन विचारः नैव आगतः। अर्थात् प्रत्याख्यान विषये केवलं सामान्येनैव अकस्वरौ तु कर्तव्यो प्रत्यङ्गं मुक्त संशयम् इत्येव रूपेण कथितवान्। तर्हि एतस्य विचारस्य कः आशयः इति किञ्चित् मनसि भवति। आचार्यः सभापति शर्मोपाध्यायः कथयति यत् न बहुव्रीहि इति सूत्रे
बहुव्रीहौ इत्यत्र विषय सप्तमी नास्ति, अपितु प्रथमार्थे सप्तमी वर्तते। तेन बहुव्रीहि संज्ञकस्य सर्वनाम संज्ञा न भवति इत्येव अर्थः भवति। तेन किम् आयातम्? तेन इत्थमेव आयाति यत् अलौकिक प्रक्रिया विग्रह वाक्ये तद्घटकानि यानि पदानि सन्ति तद्घटकाश्च सर्वादिगणपठिताः शब्दाः तेषां सर्वादीन सर्वनामानि इति सूत्रेण सर्वनाम संज्ञा भवत्येव। तस्मिन् समये अहं पिता यस्य, त्वं पिता यस्य इति विग्रहे यदा युष्मत् शब्दस्य अस्मत् शब्द सर्वनाम संज्ञा जायते एव तर्हि अकस् प्रत्ययः भवति। तेन अहकं पिता यस्य, त्वकं पिता अस्य इति विग्रहः भविष्यति। सर्वादि तत्र बहुव्रीहि संज्ञायां जातायां समासत्वात् प्रातिपदिक संज्ञायां जातायां सुबोधात् प्रत्यय सुब्लुकि सति स्वादिकार्ये सति तत्र त्वत्क पितृमत्क पितृ इत्यवस्थायाम् अत्र सर्वनाम संज्ञायाः निषेधः भवति। समुदायस्य सर्वनाम संज्ञा निषेधः, तत्र सर्वनाम संज्ञा न जायते। तेन बहुव्रीहित्वात् अत्र पूर्वपदे प्रकृते स्वरः भवति। यतोहि अत्र त्वत्क इति यः शब्दः, त्वकत् इति यः शब्दः सः तत्र सर्वनाम संज्ञकः वर्तते। तेन आद्युदात्तः तेन बहुव्रीहि संज्ञायां जातायां तत्र बहुव्रीहो प्रकृत्या पूर्वपदम् इति रीत्या त्वघटकस्य अकारः उदात्तः भवति, अन्य सर्वम् अनुदात्तं भवति इति ज्ञायते। तेन एतस्य सूत्रस्य यत् प्रत्याख्यानं भवति तत्कृते तदर्थं नास्ति। तर्हि एतस्य प्रयोजनं किं स्यात्? विश्वप्रियः। अत्र विश्वप्रिय इत्यस्य सर्वनाम संज्ञायाः अभावात् अत्र प्रिय विश्वस्मै इति न भवति, प्रिय विश्वा इत्येव भवति। यद्यपि भाष्यकार उत्सर्जन प्रतिषेधेनापि एतत् सिद्धम् इति वक्ति, अत्रैव अपि इति वक्तं वर्तते, तत्र उक्तं वर्तते उत्सर्जन प्रतिषेधेनापि। तो अपि इत्यनेन तत्र द्योतते, यतोहि बहुव्रीहि विषये सर्वनाम संज्ञां विदधाति सूत्रकारः। तेन ज्ञायते यत् बहुव्रीहि विषये उपसर्जन प्रतिषेधः न प्रवर्तते। अन्यथा बहुव्रीहि सूत्रस्य तत्र उपदेश एव न स्यात्। तत्र उपदेश सामर्थ्यात् उपसर्जनत्वेपि तत्र तदन्त सर्वनामान्तस्य प्रिय विश्व शब्दस्य सर्वनाम संज्ञायाः प्राप्तिर्भवति। तस्य निषेधाय न बहुव्रीहि सूत्रम् आवश्यकमिति वर्तते। अत्र नागेश भट्टोपि कथयति एवं च महासंज्ञा सिद्धार्थानुवादकं प्रपंचार्थं सूत्रं द्वन्द्वे च इत्यपि सूत्रम् इति सूत्रद्वयम्। अर्थात स्पष्ट प्रतिपत्तये न बहुव्रीहि इति सूत्रमपि आवश्यकं भवति, द्वन्द्वे च इति सूत्रमपि आवश्यकं भवति। उभयत्र सर्वनाम संज्ञायाः प्रतिषेधः यद्भवति, यद्यपि उपसर्जने नापि भवितुमर्हति, यत् यथा पूर्वम् अस्माभिः प्रतिपादितं
यत् बहुव्रीहि विषये तत्र सर्वत्र सर्वर उपसर्जन प्रतिषेधः न प्रवर्तते इति कृत्वा तस्य प्रतिषेधाय न बहुव्रीहो इति सूत्रं द्वन्द्वे च इति सूत्रं सूत्रद्वयमपि चरितार्थं भवति। अत्र एतस्मिन्नेव विषये सभापति सर्वोपाध्यायो अपि प्रतिपादयति न च बहुव्रीहे सर्वनामत्वा प्राप्तिः प्रिय विश्व इत्यादो विशब्दस्य उपसर्जनतया संज्ञोपसर्जनी भूतानां प्रतिषेधो वाच्य इति वार्तिकात् सर्वनामेति महासंज्ञाकरणेन च सूय प्रसिद्धार्थ सर्वार्थवाचकानामेव संज्ञाकरणात् इति वाच्यम्। सूत्रमते वार्तिका भावेन अनर्थत्वस्यापि भास्कृतो हि तत्त्वेन सूत्रमते उपसर्जनस्यापि संज्ञा प्राप्त्या न बहुव्रीहो इत्यस्य तदन्त विज्ञापनद्वारा निषेधार्थं सूत्रस्य आवश्यकत्वात् अवयव सर्वनामत्वं तु सूत्रकृत भाष्यकृतोक्तरीत्या इष्ट एवं रीत्या प्रतिपादयति यत् वार्तिक रीत्या भवतु नाम तत्र तस्य उपसर्जनत्वं किन्तु सूत्रकार रीत्या तस्य उपसर्जनत्वं नास्ति, अर्थात् उपसर्जन विषये बहुव्रीहि विषये अयं नियमः न प्रवर्तते इति कृत्वा तस्य निषेधः इति सूत्रम् आवश्यकं भवति ज्ञायते। तो एवं रीत्या इत्थं वक्तुं शक्यते यत् भाष्यकारोऽपि एतस्य सूत्रस्य प्रत्याख्यानं साक्षात् नेच्छति। अत्र अकस्वरौ तु कर्तव्य प्रत्यंग मुक्ति संशयम् इत्यस्य एतदेव तात्पर्यम् आयाति यत् न बहुव्रीहो इत्यत्र या सप्तमी विभक्ति सा प्रथमार्थे वर्तते तेन बहुव्रीहो चिकीर्षेऽर्थात् बहुव्रीहि समास विचार समये एव सर्वादीन सर्वनामानि इति सूत्रं निषिध्यते इति तु न, अपितु बहुव्रीहि संज्ञायां जातायामेव अनन्तरं तस्य सूत्रस्य प्रवृत्तिः भवति इति वक्तुं शक्यते। तस्मिन् समये बहुव्रीहि संज्ञायाः अभावात् बहुव्रीहि संज्ञायां जातायां तत्र सुपोधाय प्रातिपदिक संज्ञा सुब्लुक् कृते सते प्रिय विश्व इत्यवस्था भवति। तस्मिन् एवं तत्क पितृक मत्क पितृक इति शेषात् विभाषा इत्यनेन तत्र समासान्तक प्रत्यये सति तादृशं स्वरूपं जायते। तद्रीत्या तत्र तस्मिन् समये तत्र सर्वनाम संज्ञा निषेधः बहुव्रीहि सूत्रेण भवति वक्तुं शक्यते। अग्रे भिन्नः विचारः आगच्छति। प्रतिषेधे भूतपूर्वस्य उपसंख्यानम् इति वार्तिकं वर्तते। एतद्वार्तिकं न्यूनता परिहाराय तत्र उक्तं वर्तते प्रतिषेधे भूतपूर्वस्य उपसंख्यानं कर्तव्यम् आढ्यः भूतपूर्वः इति आढ्यपूर्वः आढ्यपूर्वाय देहि। तो प्रतिषेधे भूतपूर्वस्य उपसंख्यानं करणीयम् अर्थात् प्रतिषेधे भूतपूर्वस्य तस्य किं तात्पर्यम् अर्थात् अत्र आढ्यो पूर्वः आढ्यः भूतपूर्वः इति आढ्यपूर्वः अत्र पूर्वशब्दः वर्तते। तेन पूर्वशब्दस्य अत्र सत्वात् अत्रापि सर्वनामस्य संज्ञा स्यात् न बहुव्रीहि इति सूत्रेण सर्वाद्यन्तस्यापि सर्वनामकार्याणि भवन्ति इति कृत्वा आढ्यपूर्वो इत्यत्रापि अत्र भवितुम् अर्हति सर्वनामसंज्ञा। तेन आढ्यपूर्वस्मै आढ्यपूर्वाय इति रूपद्वयं तत्र प्राप्तं भवति। तत्र भाष्यकारः कथयति प्रतिषेधे भूतपूर्वस्य उपसंख्यानं प्रतिषेधे भूतपूर्वस्य उपसंख्यानं करणीयम् अर्थात् तत्र भूतपूर्वशब्दः ग्रहीतव्यः स्यात्। भूतपूर्वार्थक पूर्वाद्यन्तस्य समासस्य एव रूपेण तत्र ग्रहणं क्रियते तेन तस्य निषेधः भवति। अग्रे वार्तिककारः कथयति
प्रतिषेधे भूतपूर्व संख्यानार्थक्यम पूर्वादीनां व्यवस्थायाम इति वचनात्। अर्थात प्रतिषेधे भूतपूर्व से संख्यानम करणम, यद भूतपूर्व शब्द घटका है भूतपूर्व शब्दावती पूर्व शब्द स्वतंत्र नास्ति कृत्वा अत्र सर्वनाम संज्ञा प्रवर्तत एव न तस्य निषेध से आवश्यकता न भवति इति यत् प्रतिपादनं वर्तते तत् न समीचीनं। कथं? यतो हि पूर्वादीनां प्रयोगः सामान्येन न भवति, अवति व्यवस्थया भवति, स्वाविधेयापेक्षा व्यवस्था। यत्र स्मात् पूर्वः अस्मात् परः एव रूपेण अवधेः नियमस्य अपेक्षा न भवति तत्र व्यवस्था न जायते। यत्र अवधि नियमस्य अपेक्षा भवति तत्र व्यवस्था भवति, तत्रैव सूत्र सर्वाधिकार्यं जायते। तत्र प्रतिषेधे भूतपूर्वस्य संख्यानम् अनर्थकम् अत्र आवश्यकं नास्ति। किं कारणं? पूर्वादीनां व्यवस्थायाम् इति वचनात्। अर्थात पूर्वपरावर्ति क्षणोत्तरा प्राणि व्यवस्थायाम संज्ञायाम इति सूत्रे व्यवस्थायाम इत्युक्तं वर्तते। अत्र भूतपूर्व शब्दः व्यवस्थायाम अस्त्येव न इति कृत्वा स्वयमेव तत्सर्वनाम संज्ञा न भविष्यति। कथम अत्र निषेधः, अर्थात निषेधस्य आवश्यकता न भवति। तो अनेन तात्पर्यम् एतस्य सूत्रस्य आगतं यत् न बहुव्रीहि इति सूत्रस्य प्रत्याख्यानं यद्यपि सामान्य दृष्टा प्रतीयते यदा बहुव्रीहि इति विषय सप्तमी आश्रियते, किंतु यदा बहुव्रीहौ इत्यत्र न बहुव्रीहि तत्र बहुव्रीहौ इत्यत्रापि चेत् प्रथमार्थे सप्तमी स्वीकृते तर्हि न काचन हानिः। तो येन सूत्रकार सूत्र वचनस्यापि सिद्धिः स्यात्, भाष्यकारस्य वचनस्यापि सिद्धिः स्यात्। ये तत्र भिन्न मतानुयायिनः सन्ति तेषां निराकरणं भवेत् इति कृत्वा एतादृशं व्याख्यानं तत्र समाश्रयणं समयैरपि सेनुशीकैः इत्थम् एतस्य सूत्रस्य व्याख्यानं सम्पद्यते। द्वन्द्वे च इति सूत्रस्य विषयेपि तथैव स्वीकरणं। द्वन्द्वे च इत्यत्र द्वन्द्वे इत्यत्रापि प्रथमार्थे सप्तमी, अर्थात द्वंद्व समास संज्ञकः यः समुदायः तस्य समुदाय से प्राप्ता या सर्वनाम संज्ञा स प्रतिषिध्यते इत्युक्तम्। द्वन्द्वे चिकीर्षते इति तत्रापि एवं भूतः अर्थात तस्य सूत्रस्य न करणीयः इति अनेन स्पष्टं भवति। तृतीया समासे बहुव्रीहि समास विषये सर्वनाम संज्ञा प्रतिषेधः संजातः, द्वंद्व विषय प्रतिषेधः संजातः, तत्पुरुषेऽपि निषेधः भवति। कुत्र? तृतीया समासे इत्युक्तं वर्तते। अर्थात यत्र तृतीया तत्पुरुष समासः वर्तते तत्रापि समास तत्र समास तत्र सर्वान्तः या सर्वादिगणान्तः यः भूतः तृतीया समासः तत्रापि समास बहुव्रीहि सर्वनाम संज्ञा प्रतिषेधः भवति। अत्र विचारः भवति, यतोहि अत्र समासस्य प्राक्कारात् समासः इति समासस्य अधिकारः चलति। तस्मादेव तत्र समासस्य ज्ञानं स्यात्। सूत्रे तृतीया समास इति सूत्रे समासित कथनस्य का आवश्यकता इति प्रश्नः भवति। समासे इति वर्तमाने पुनः समास ग्रहणं किमर्थम् इति प्रश्नः। अत्र भगवान् भाष्यकारः प्रतिपादयति अथ तृतीया समासो अस्तेव प्राथमिकलिकः यस्मिन् ऐकपद्यम् ऐकश्वर्यम् एक विभक्तित्वं च। अर्थात तृतीय समास विषये भी तथैव यत्र तृतीया समासः भवति तर्हि समासः इति सूत्रेण अन्तोदात्तता भवति। अतः एकपद्यत्वम् अर्थात एकार्थीभावः आगच्छति। ऐकश्वर्यं
यथा पूर्वं समासान्तो उदात्तः भवति, एक ऐश्वर्यं भवति, एक विभक्तित्वञ्च, अर्थात एक कारक विभक्तित्वमपि भवति। तो एवं रीत्या अयं तृतीयः समासः अस्ति प्रथमकाल्पिकः। तो अस्ति तादर्थाच्छाद्यम्। अत्रापि अत्र लौकिक प्रक्रियावाक्य रीत्या अत्र अलौकिक प्रक्रियावाक्यस्य ग्रहणं भवति। तेन लौकिक प्रक्रियावाक्य प्रदर्शनम् अलौकिक प्रक्रियावाक्यस्य बोधकं वर्तते। तादर्थाच्छाद्यम् इत्यस्य तात्पर्यम् आगच्छति। अर्थात तृतीया समासार्थानि पदानि तृतीया समास इति पदेन उच्यन्ते। तृतीया समासार्थानि कानि पदानि भवन्ति? लौकिक प्रक्रिया विग्रह घटक वाक्यानि पदानि भवन्ति। अतएव अर्थ यत् तादर्थात् अच्छेदं तस्येति ग्रहणम्, अर्थात् अलौकिक प्रक्रिया वाक्यस्य ग्रहणं भवति, तत्रैव सर्वनाम संज्ञा निषेधः भवति इति अनया रीत्या प्रतिपादयति। अथवा इत्यनेन किमपि भिन्नं समाधानं जायते। अथवा समासे इति वर्तमाने पुनः समास ग्रहणस्य एतत् प्रयोजनम्। योगांगम यथोपजायेत। तो समासे इति वर्तमाने पुनः समास ग्रहणं किमर्थं वर्तते? योगांगम यथोपजायेत। उपजायेत नाम विज्ञायेत। सति च योगांगे योग विभाग करिष्यते। यदा योगस्य योगांगम विद्यमानं भवति तदा योग भागः भवति। कः योग विभागः स्यात्? तो तृतीया समासे इत्यत्र तृतीया इति एकः योगः, समासे इति भिन्नः योगः। तो तृतीया इति योगस्य कः अर्थः? तृतीया समासे सर्वादीनि सर्वनाम संज्ञानि न भवन्ति। तृतीया समास विषये यानि समास घटकानि पदानि सर्वादिगण पठितानि तानि सर्वनाम संज्ञानि न भवन्ति इत्यर्थः। तेन मासात् पूर्व इति मासपूर्वः मासपूर्वादेहि अत्र सर्वनाम संज्ञान्तस्य मासपूर्व शब्दस्य सर्वादीन इत्यादि सूत्रेण अत्र सर्वनाम संज्ञा न भवति। तेन मासपूर्वादेहि इत्यवति मासपूर्वस्य देहि इति पूर्वस्मै देहि इति न भवति। एवं संवत्सरात् पूर्वः इति संवत्सर पूर्वः या एवं तत्र मासेन पूर्वः मासपूर्वः संवत्सरेण पूर्वः संवत्सर पूर्वः एवं अत्र तृतीया समासमादाय अत्रापि तथा भवति। तेन एतस्य सर्वनाम संज्ञा निषेधः सत्वात् अत्र सर्वनाम संज्ञोद्देश्यानि यानि कार्याणि तानि न भवन्ति इत्यर्थः। ततः असमासे इति योगः। समासे असमासे तृतीया सर्वादीनि सर्वनाम संज्ञानि न भवन्ति। असमासे अर्थात यत्र समासः नास्ति तत्र तृतीयायाः सर्वादीन सर्वनाम संज्ञानि न भवन्ति। तृतीयायाः तत्र सर्वनाम संज्ञा मासेन पूर्वाय देहि इत्यत्रापि तृतीयायाः अत्र वर्तमानत्वात् अत्र पूर्व शब्दस्य सर्वनाम संज्ञा निषेधः भवति। तात्पर्यं किम्? अर्थात अत्र तृतीया समासे यत्र समास घटकं सर्वादिगण पठितः शब्दः समास घटकः विद्यते तादृश तत् शब्द विशिष्टस्य शब्दस्यापि सर्वनाम संज्ञा न भवति। अलौकिक प्रक्रिया वाक्येपि तृतीयान्तत्वेन युक्तः तत्र लौकिक प्रक्रिया वाक्ये यः शब्दः वर्तते सर्वादिगण पठितः तस्यापि सर्वनाम संज्ञा निषेधः भवति इति असमासे इत्यस्य तात्पर्य। असमासे नाम लौकिक प्रक्रिया विग्रह वाक्येपि तृतीयायाः सर्वादि सर्वेति न भवन्ति। तृतीयायाः तत्र विद्यमाने पूर्वादीनां शब्दानाम् अर्थात् समास घटकानां सर्वादिगण पठितानां शब्दानां तत्र सर्वनाम संज्ञा न भवति। मासेन पूर्वाय देहि इति भवति, मासेन पूर्वस्मै देहे इति न भवति इत्यर्थः। तो अनेन आप स्पष्टं भवति लौकिक प्रक्रिया वाक्येपि तत्र सर्वनाम संज्ञा निषिध्यते समास संज्ञायाः अप्राप्तायाम् अवस्थायां
अथ च समस्तः यः शब्दः एवं भूतः वर्तते यत्र तृतीयः समासः वर्तते तत्रापि तत् सर्वनाम संज्ञा घटितस्य तृतीया समस्तस्य समाससंज्ञकस्य शब्दस्यापि सर्वनाम संज्ञा निषेधः भवति। इत्थम् अयं विचारः सञ्जातः। अग्रे वर्तते विभाषा जसि इति सूत्रम्। जसः कार्यं प्रति विभाषा। अत्रापि द्वन्द्वे च इति सूत्रेण द्वन्द्वे सर्वनामसंज्ञा निषेधः प्राप्नोति, किन्तु एतत् सूत्रं जस विषये वैकल्पिकं सर्वनामसंज्ञायाः निषेधं विदधाति, नित्यं न विदधाति। तेन सर्वनामसंज्ञायां जातायां तत्र सर्वादिगण पठितस्य तादृशस्य शब्दस्य या प्राप्ता सर्वनामसंज्ञा सा जसिवा भवति इति कृत्वा तत्र अकच प्रत्ययः न भवति इति तस्य तत्र प्रयोजनम् अनेन सिद्ध्यति। अग्रे सूत्रं वर्तते पूर्वपरावरदक्षिणोत्तरापराधराणि व्यवस्थायाम संज्ञायाम्। एतस्मिन् सूत्रविषये पूर्वं सिद्धान्तकौमुद्यां विचार्यते, किन्तु तत्र विचारः आगतः, अनन्तरम् अत्र विचारः भविष्यति। तत्र सूत्रं वर्तते, एतत् यत् सूत्रं तस्य किं मुख्यं तात्पर्यम् आगच्छति, किन्तु तत्र प्रतिपादितमस्ति, एतावत् विचार्यते। तत्र पूर्वपरावरदक्षिणोत्तरापराधराणि व्यवस्थायाम संज्ञायाम् एतस्मिन् सूत्रे तत्र पूर्व पर अवर दक्षिण उत्तर अपर अधर एते ये शब्दाः सन्ति, तेषां व्यवस्थायाम् असंज्ञायां गणपाठात् नित्यं प्राप्ता या सर्वनाम संज्ञा सा जसिवा स्यात्। अर्थात् जसि विषये जसि तत्र प्रत्यय विषये अनेन सूत्रेण सर्वनाम संज्ञायाः वैकल्पिकत्वं साध्यते। पूर्वादीनां तत्र सर्वनाम संज्ञा सर्वादीनि सर्वनामानि इति सूत्रेणैव सर्वत्र प्राप्ता वर्तते। सा सर्वनाम संज्ञा जसि विषये तत्र विकल्पेन प्रवर्तते। कुत्र व्यवस्थायाम् असंज्ञायां। व्यवस्थानां किं? स्वाभिधेयापेक्षा वधिनियमो व्यवस्था। एतस्य किं तात्पर्यम्? तत्र स्वपूर्वादीनां शब्दानाम् अविधेयः अर्थात् यः अर्थः पूर्वत्वादि रूपः प्रतीयमाना दिग्देशकाल रूपः तेन अपेक्षते या अवधि सा स्वाविधेय अपेक्षावधि। अस्मात् पूर्वः, अस्मात् पश्चिमः, अस्मात् दक्षिणः, अस्मात् अपरः, अस्मात् अधरः एवं रूपेण या तत्र अपेक्षा भवति। तो अपेक्षायाः यः अपेक्षा अवधि तो वेद तो अवधेः अपेक्षायाः यः नियमः सव्यवस्था, अर्थात् यत्र अवध्यपेक्षा भवति तेषामेव सर्वनाम संज्ञा भवति, पूर्वादीनाम् अन्येषां न भवति इत्यर्थः। तेन तथा अत्र तु तादृशं स्वरूपं वर्तते। अतः व्यवस्था विषये पूर्वादीनां सर्वनाम संज्ञा जसि विकल्पेन भवति। जस् भिन्न विषये तत्र सर्वनित्यं सर्वनाम संज्ञा प्रवर्तते। अग्रे सूत्रं भिन्नमपि सूत्रं प्रथितं वर्तते, पूर्वादिभ्यो नवभ्यो वा। पूर्वादिभ्यो नवभ्यो इत्यत्र ङित् प्रत्यय विषये वैकल्पिकी प्रवृत्ति सर्वनाम संज्ञा तत्रापि साध्यते। अतएव अवरादीनां च पुनः सूत्रपाठे ग्रहणानर्थक्यं गणे पठितत्वात्। अत्र प्रश्नः भवति, पूर्वापरावरदक्षिण इति सूत्रे पुनः पूर्वादीनां ग्रहणं किमर्थं वर्तते? पूर्वादीनि व्यवस्थायाम् असंज्ञाम् इति सूत्रं स्यात्। अत्र कारणं किं वर्तते? अवरादीनां च पुनः सूत्रपाठे ग्रहणम् अनर्थकम्। किं कारणं? गणे पठितत्वात्। गणे हि एतानि पठ्यन्ते, तेषां गणे तादृशः पाठः वर्तते। कथं पुनः अत्र पाठः वर्तते? कथं पुनर्ज्ञायते सः पूर्वपाठः अयं पुनः पाठः इति?
अत्र प्रश्नः भवति भवतु नाम यतो हि तादृशी एव आनुपूर्वी अत्र वर्तते। पूर्व परावर दक्षिणोत्तरा पराधाराणि व्यवस्थां संज्ञायाम् इति गणेपि पाठः वर्तते। गणसूत्रेषु मध्ये अत्रापि तादृशमेव भिन्नं सूत्रस्वरूपं नास्ति, तादृशमेव वर्तते। अत्र कथम् एतस्य ज्ञानं स्यात्? गणपठितः पाठः पूर्वः, अयं सूत्रकार पठितः पाठः पश्चात् वर्तते। एतस्य ज्ञानं कथं भवति? स पूर्वपाठः अयं पुनः पाठः। यद्यपि सामान्य रूपेण इत्थं क्वचित् प्रमाणं नास्ति। पूर्वं गणपाठः नियत सन्निवेशः व्यवस्थितः वर्तते, पश्चात् सूत्रपाठः। अत्र आदिशब्दः यः वर्तते सः प्रकारवाची, दृष्टः व्यवस्थावाची च। सर्वादीन इत्यत्र आदिशब्दः प्रकारार्थतापि तत्र संभवति इति तत्र प्रकारार्थकः वर्तते। प्रकारार्थ प्रदर्शनाय एव पश्चात् तत्र गणानां पाठः भवति। ये विद्वांसः सन्ति ते गणपाठं स्वीकुर्वन्ति। तेन गणपाठः पश्चात् पाठः, सूत्रपाठः पूर्वपाठः वर्तते इति तस्य ज्ञानं वर्तते। अत्र यत्र श्रेणादयः पठ्यन्ते कृतादिराकृतगुणः इत्यपि तत्र उक्तं वर्तते। एतस्य ज्ञानं कथं स्यात् इति वर्तते। तो तानि हि पूर्वादीनि इमानि अवरादि। एतस्य किं तात्पर्यं? तानि पूर्वादीनि इमानि अवरादीनि। तस्य तात्पर्यं वर्तते यत् पूर्वपरावर दक्षिणोत्तरापराधाराणि व्यवस्था संज्ञायाम् इति सूत्रपाठः यः वर्तते सः पूर्वपाठः वर्तते। अतः तानि पूर्वादीनि इमानि अवरादीनि। अत्र पूर्वकालपठितत्वात् पूर्वशब्देन समेषां ग्रहणं वर्तते। पूर्वशब्देन अत्र सर्वशब्दः अपि अभिधीयते। पूर्वादीन अर्थात् सर्वादीनि। तानि हि सर्वादीनि इमानि अवरादीनि। तो सर्वादीन इत्यत्र व्यवस्थितत्वात् तादृशः अर्थः वर्तते। अत्र अवरादीनि अनेन तत्र तेषां ग्रहणं भवति। इत्थम् एतस्य तात्पर्यम् आगच्छति। इमान्यपि पूर्वादीनि। भाष्यकारः कथति यतो हि एतानि पूर्वादीनि सन्ति। पूर्वपरावदीति स्वरूपं वर्तते। तत्र भाष्यकारः पुनः प्रतिपादयति अयं तर्हि आचार्यप्रवृत्तिर्ज्ञापय ज्ञापयति स पूर्वपाठः अयं पुनः पाठः इति। अर्थात् अत्र किं प्रमाणं सः पूर्वपाठः अयं पुनः पाठः? तो अत्र प्रमाण सूत्रकारः एव वर्तते। पूर्वादिभ्यो नवभ्यो वा। तो पूर्वादिनवत्वं तदैव आगच्छति यदा पूर्वः पाठः स्वीक्रियेत, अन्यथा नवभ्यम् इति इत्यस्य बाधा स्यात्। इति नवग्रहणं करोति नवैव हि पूर्वादीनि। पूर्वादीनि नवैव सन्ति, ततः अधिकानि न सन्ति इत्यर्थः। इदं तर्हि प्रयोजनं व्यवस्थायाम् असंज्ञायाम् इति वक्ष्यामि। अर्थात् एतेषां पूर्वादीनां शब्दानां यत्र प्रयोगः भवति तत्र व्यवस्थायामेव स्यात् एवं असंज्ञायामेव स्यात्। अत्र तत्र उच्यते यत् एतदपि नास्ति प्रयोजनम् एवं विशिष्टान्येव एतानि गणे पठ्यन्ते। अर्थात् एवं अर्थ विशिष्टान्येव एतानि पदानि गणे सर्वाणि गणे पठ्यन्ते, तत्र न कश्चन दोषः। इदं तर्हि प्रयोजनं द्व्यादिपर्युदासेन पर्युदासो मा भूत्। द्व्यादिपर्युदासेन, द्व्यादिपर्युदासः कुत्र वर्तते? द्विपर्यन्तानामेवेष्टिः यदादीनाम् इति विषये। तत्र द्वादिपर्युदासेन एतेषां पर्युदासः मा भूत्। अर्थात् तेषां तत्र सर्वादित्वेन सर्वेषां ग्रहणं स्यात्।
एवं न भवेत्। यतदादीनि पठित्वा गणे कैश्चित् पूर्वादीनि पठितानि तत्र अद्वयादिभ्यः तस्लादीनां प्रतिषेधः प्राप्नोति। ततः पुनः सर्वनाम संज्ञाया तस्लादि सदादिर्विधीयते। तो द्व्यादि परिदासेन परिदाः द्व्यादि परिदासेन एतस्य तात्पर्यं भवति अद्वयादिभ्यः इति तस्लादीनां यः प्रतिषेधः तस्य प्रतिषेधस्य अत्र प्रवृत्तिर्न स्यात् इति तात्पर्यं। यथा अनुलक्षणे अत्र हेतु तृतीया वर्तते तेन अत्र एतादृशः तत्र विचारः जायते। तो इदं तर्हि प्रयोजनं द्व्यादि परिदासेन परिदासः न स्यात् द्व्यादि इत्यनेन तेषां ग्रहणं न स्यात् अन्यथा तस्लादीनां तत्र प्रसिद्ध व्यवहारः तेन पर्वतः आद्यतः परितः पूर्वतः एतेषां प्रयोगाणां साधुत्वं जायते। भाष्यकारः कथयति एतदपि नास्ति प्रयोजनम्। एतत् सूत्रस्य एतत् प्रयोजनं नास्ति। आचार्यप्रवृत्तिर्ज्ञाप्यति नैषां द्व्यादिपरिदासेन परिदासः भवति इति यदं पूर्वत्र सिद्धं निपातनं करोति। पूर्वत्र सिद्धं तो पूर्वत्र इति शब्दस्य यादृशं स्वरूपं सिद्ध्यति तेन ज्ञायते यद्व्यादि विषये एतत् अयं प्रतिषेधः अत्र न प्रवर्तते। वार्तिककारश्च पठति जस् भावति चेदुत्तरस्य ढस्याभावात् अपवादप्रसंगः इति वार्तिककारस्य पाठः। तो जस् भावादिति चेत् अर्थात् जस् भावः चेत् स्यात् तर्हि उत्तरत्र ढस्याभावात् तत्र ढत्वं न स्यात् तेन ढत्वापवादप्रसंगः ढस्याभावात् अपवादप्रसंगः स्यात्। तत्र विचारः भवति इदं तर्हि प्रयोजनं जस् विभाषां वक्ष्यामि अर्थात् पूर्वादीनां जस् विषये विकल्पेन सर्वनाम संज्ञायाः प्रवृत्तिर्भवति एवं अत्र विचारः जायते। अग्रे सूत्रं वर्तते स्वम्यज्ञाति धनाख्यायाम्। अत्र प्रश्नः भवति अत्रापि तत्र अज्ञाति धनवाचिनः स्वशब्दस्य सर्वनाम संज्ञा जसि वा स्यात् तत्र आख्याग्रहणं किमर्थं वर्तते धनाख्यायाम्। तत्रोच्यते ज्ञाति धन पर्यायवाची यः स्वशब्दः तस्य यथा स्यात् इह माभूत् स्वे पुत्राः स्वाः पुत्राः स्वे गावः स्वाः गावः। तो ज्ञाति धन पर्यायवाचिनः यह स्वशब्दः भवति तत्र तु इयं संज्ञा सर्वादि संज्ञा न भवेत् अन्यत्र भवेत्। यथा स्वशब्दः यदा आत्मा आत्मीयवाची भवति इमे पुत्राः स्वे पुत्राः स्वाः पुत्राः स्वे गावः स्वा गावः अत्र भवदित्यर्थः। तो इत्थं तत्र विचारः एतेषु सूत्रेषु सञ्जातः। अग्रे सूत्रं वर्तते अन्तरं बहिर्योगोपसंज्ञानयोः। अर्थात् बहिर्योग योगार्थकः उपसंज्ञानार्थकः यः अंतरशब्दः तस्य सर्वनाम संज्ञा जसिवात् भवति। अत्र विचारः कश्चन प्रवर्तते यत् उपसंज्ञान ग्रहणानर्थक्यं बहिर्योगेन कृतत्वात्। अत्र उपसंज्ञान ग्रहणस्य का आवश्यकता? बहिर्योगेन कृतत्वात् अर्थात् बहिर्योग इति शब्देनैव तस्य सिद्धिर्जायते। किं तत्र अत्र उपसंज्ञान ग्रहणस्य का आवश्यकता? अन्तरं बहिर्योग संज्ञानयोः इति सूत्रविषये चर्चा भवति। तत्रोच्यते नवा शाटक युगाद्यर्थं। नवा अनर्थकं किं कारणं? शाटक युगात्यर्थं शाटक युगात्यर्थं तर्हि इदं स्यात् यत्र एतन्न ज्ञायते किम अंतरीयम किम उत्तरीयम। अर्थात् यदा एका एव शाटिका भवति तदा तु तस्य ज्ञानं जायते कश्चन स्थितिर्भिन्ना न भवति। यदा शाटकद्वयं तदा शाटकद्वये शाटकयुगार्थं तत्र धारणं क्रियते तत्रैव विकल्पः भवति। इदम् अयं शाटकस्य भागः
उत्तरीयं भवतु वा आन्तरीयं वा भवतु। आन्तरीयं चेत् तस्य विषये भिन्नं स्वरूपं स्यात्, उत्तरीयं चेत् भिन्नं स्वरूपं स्यात्। तस्मिन् विषये तत्र उपसंज्ञानग्रहणम् अत्र आवश्यकं भवति इति तस्य तात्पर्यं जायते। अत्रापि स एव मनुष्यः प्रेक्षापूर्वकारी भवति, यः निर्गातं तस्य भवति इदम् अन्तरीयम् इदम् उत्तरीयम्। तो यह प्रेक्षापूर्वकारी भवति, यः पूर्वतया जानाति तस्य निर्गातं भवत्येव, इदम् अन्तरीयम् इदम् उत्तरीयम्। फलतः एतस्य अर्थे अत्र उपसंज्ञानग्रहणम् आवश्यकं नास्ति। अपुरीति वक्तव्यम् इत्यत्र वार्तिकं वर्तते। इह मा भूतान्तरायां पुरी वसति, अत्र सर्वं शोभनं वर्तते, तथापि यत्र अपुरी विषये अयं निषेधः प्रवर्तते। फलतः अत्र निषेधस्य निषेधः न भवति, तेन अन्तरायां पुरी वसति, अत्र सर्वनामसंज्ञा निषेधः जायते। पुनः अत्र वा प्रकरणे तीयसंज्ञित्सूपसंख्यानम् अर्थात वैकल्पिक सर्वनामसंज्ञा निषेधः यत्र भवति तस्मिन् विषये यत्तीय प्रत्ययान्तः शब्दः वर्तते, तत्रापि तत्र सर्वनामसंज्ञा तत्र ङित् विषये भवति, ङित् प्रत्यय विषये। तेन चतुर्थेकवचने द्वितीयायै द्वितीयस्यै इति रूपद्वयं सिद्ध्यति, तृतीयायै तृतीयस्यै इति रूपं जायते तीय प्रत्ययान्तस्य विषये। अन्यत्र विभाषा द्वितीया तृतीयाभ्याम इत्येतन्न वक्तव्यो भवति, एतस्य आवश्यकता न जायते। तो किं पुनरत्र जाय, अर्थात कः विचारः अत्र सिद्धान्तत्वेन गृह्णीयः इति विषये उच्यते। उपसंख्यानमेव अत्र जाय, अर्थात वात् प्रकरणे तीयसंज्ञित्सूपसंख्यानम् इति यत् कथनं वर्तते वार्तिककारस्य, तत् कथनं ग्राह्यं वर्तते। तेन ङित् विषये, ङित् प्रत्यय विषये अत्र सर्वनाम संज्ञा भवति वैकल्पिकी। तेन यदा सर्वनाम संज्ञा तदा द्वितीयस्मै यदा न भवति तदा तत्र द्वितीया इति पुल्लिङ्गवत् रूपं निष्पद्यते। एवं तृतीयाय तृतीयस्मै इत्यस्यापि ज्ञानं जायते। इत्थम् अद्य एतानि सूत्राणि कथितानि सन्ति। अग्रे तत्र अपरं सूत्रं वर्तते स्वरादिनिपातम् अव्ययम्। एतत् सूत्रं स्वरगण पठितानां निपातानां च अव्ययम् इति संज्ञायां विधाति। किमर्थं पृथक्क्रयणं स्वरादीनां क्रियते न चादिषु चादिष्ये पठ्येन। तो स्वरादिनिपातम् अव्ययम् इत्यत्र स्वरादीनां ग्रहणं किमर्थम् अत्र वर्तते? चादिष्ये तेषां पाठः स्यात्। तदा उच्यते चादीनां वै असत्वचनानां निपातसंज्ञा, स्वरादीनां पुनः सत्ववचनानाम् असत्ववचनानां च। अर्थात् तत्र चेत् चादि विषये तेषां पाठः स्यात् तर्हि भिन्न स्थितिः भवेत्। समेषां चादीनां तदैव निपातसंज्ञा भवति यदा ये ते असत्ववाचिनः भवन्ति। सत्ववाचिनश्चेत् सत्वं नाम द्रव्यं, तो द्रव्यवाचिनः अद्रव्यवाचिनः, तो अद्रव्यार्थाश्चादयः निपातसंज्ञकाः भवन्ति। स्वरादीनां पुनः सत्ववचनानाम् असत्ववचनानाम्, अर्थात् ये सत्ववचनानि सन्ति तेषां विग्रहणं वर्तते, असत्यवचनानि सन्ति तेषां विग्रहणं वर्तते। तद् एतत् समीचीनं न भवति। अथ किमर्थम् उभे संज्ञे क्रियेते न निपातसंज्ञैव? तत्र संज्ञाद्वयं क्रियते, उभे संज्ञे क्रियेते, तत्र निपातसंज्ञा कथं न भवति? अत्र उच्यते नैवं शक्यं निपात एकाचन इति प्रगृह्यसंज्ञा उक्ता सा स्वरादीनामपि एकाचां प्रसज्येत। स्वरानिपातमव्ययम् इति सूत्रेण यह संज्ञा वर्तते स्वरादीनां सा अपि एकाचां प्रसज्येत। एकाच्त्वस्य शब्दस्य विषये प्रसिद्धिः भवति। एवं तर्हि अव्ययसंज्ञैव स्यात्, शब्दस्य अव्ययसंज्ञैव स्यात्, अन्यत् किमपि न स्यात्। तच्च अशक्यं वक्षतेत् अव्यये नैकूय निपातानां
एतस्मिन् विषये तत्र शोधकार्यं नारायण तो एतस्मिन् विषये तत्र तर्हि अत्र एवं तर्हि अव्ययसंज्ञैव स्यात् तच्चाशक्यम् अर्थात केवल अव्ययसंज्ञा न बहुत अव्यय नय कुपा नय कुनिपातानां अव्यय नय कुप निपातानाम एतेषां यत् तत्र वर्तते अव्यय विषये न इत्यस्य कु अर्थात वर्गस्य निपातानाम इत्येषां संग्रहणं भवति तद्गरीयसा न्यासेन परिगणनं कर्तव्यम् अर्थात अधिकस्य अधिकानां शब्दानां ग्रहणं करणीयं स्यात् तस्मात् पृथक् ग्रहणं कर्तव्यम् अर्थात पृथक् ग्रहणं तत्र करणीयम् उभे संज्ञे च कर्तव्यते संज्ञाद्वयमपि तत्र करणीयं जायते इत्यर्थः इत्थम् अद्य क्वश्चन भूयान अनेकेषां सूत्राणां व्याख्यानम् अद्य सम्पन्नम् अत्र विरम्यते सर्वेभ्यो नमः।